ईपीजी पाठशालायां भवतां भवतीनां च स्वागतमस्ति। मम नाम रामराज उपाध्यायः। श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे पौरोहित्य विभागे उपाचार्योऽस्मि। इदानीं सामवेदस्य तृतीय पाठस्य अवलम्बनं कृत्वा अत्र पौमानकाण्डस्य द्वितीया दशत्याः वर्णनम् अत्र भविष्यति। अस्मिन् वर्णने सामवेदस्य आग्नेयपर्वणः परिचयः आदौ प्रस्तावना अहं प्रस्तौमि। यजुर्वेदभाष्ये प्राप्यते तत्रादौ ब्रह्मपरम्परया प्राप्तं वेदं मन्दमतीन् मनुष्यान् विचिन्त्य तत्कृपया चतुर्धाभ्यस्य ऋक्यजुःसामाथर्वाख्यान् चतुरो वेदान् फैलवैसम्पायन् जैमिनी सुमन्तुभ्यः क्रमात् उपदिदेशः इत्यनेन प्रकल्पेन एवं विनिश्चितो भवति ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदश्च एते चत्वारो वेदाः भवन्ति, परञ्च त्रयः वेदाः सन्ति इत्यपि प्राप्यते। गद्य पद्य गीत्यात्मकादीनि सन्ति अस्य विभाजनस्य आधारः। पद्यात्मकः अस्ति ऋग्वेदः, गद्यात्मकः अस्ति यजुर्वेदः, गीत्यात्मकः अस्ति सामवेदः। यजुर्वेदे यज्ञादि क्रियाकलापानां प्रतिपादनार्थम् आवश्यकाः ये मन्त्राः सन्ति ते सर्वे सङ्गृहीताः विद्यन्ते। यजनं यज्ञः इति त्रिविधाः आचार्याः वदन्ति, यथा देवपूजनं दानं सङ्गतीकरणं च। यत्र देवानां पूजनं भवति तत्र यज्ञस्य प्रथमः प्रकल्पः अस्ति यस्य नाम अस्ति पूजनं। द्वितीयः प्रकल्पः अस्ति दानम्। अस्मिन् पात्रम् उद्दिश्य द्रव्यस्य त्यागं क्रियते। परस्वत्वोत्पत्तो द्रव्यस्य त्यागो दानम् इति दानमयूखे प्रतिपादितोऽस्ति। अग्रे सङ्गतीकरणम् अस्ति। यजनं धर्मदेशजातमर्यादा रक्षणाय महान्तो विद्वांसः जनानाम् एकत्रीकरणं सङ्गतीकरणम् अस्ति। अर्थात् यज्ञादीनां सम्पादनाय देवानां पूजनं दानं सङ्गतीकरणम् इमानि सर्वाणि आवश्यकानि सन्ति। अत्र सामवेदे गीत्यात्मकाः मन्त्राः सन्ति। सामवेदस्य ऋत्विजनाम उद्गाता अस्ति। उद्गाता मन्त्राणां गायनं करोति। मन्त्राणां गायनेन देवाः प्रसीदन्ति। अत्र वक्तुं शक्नुवन्ति भवन्तः देवानाम् अत्र का आवश्यकता, परञ्च अस्माकं मतम् अस्ति भूमिः जलम् अग्निः वायुः आकाशञ्च। एतेषां विना न केवलं मनुष्याणाम् अपि तु सर्वेषां प्राणिनां येषाम् उपस्थितिः पृथिव्योपरि वर्तन्ते तेषां जीवनं सम्भावितं नास्ति। एतावता एतेषां पञ्चतत्त्वानाम् आवश्यकता अस्ति। एतेषां पञ्चतत्त्वानां निर्माणं मनुष्यः कर्तुं शक्नोति? वर्तमाने तु कृत्रिमरूपेण उपायः करोति, परञ्च सम्यक्तया देवानां प्रसादादेव
एतेषां सर्वेषां साधनानां उपलब्धिः अस्माकं पार्श्वे वर्तते। तर्हि आवश्यकम् अस्ति देवानां कृते अस्माकं किञ्चित् कर्तव्यं भवेत्। तर्हि कर्तव्यं किमस्ति? यज्ञादि कर्म करणीयः। गीतायां लिखितमस्ति, परस्परं भावयन्तः श्रेयं परम अवाप्स्यथः। वेदस्य मंत्रः अस्ति, देहि मे ददामि ते। परस्परः भावयन्तो भूत्वा एव सर्वाणि कार्याणि संपाद्यन्ते। अतः उद्गाता जेन प्रकारेण साममंत्राणां गायनं करोति तेन देवाः झटिति प्रसन्नाः भवन्ति, तथा च तस्य पूजकस्य यत्किमपि मनोभिलषितः भवति तस्य सर्वस्य पूर्तिं करोति। अतः सामवेदस्य द्वितीयां दशत्यां ये मन्त्राः सन्ति तेषां सर्वेषां मन्त्राणाम् अत्र अस्मिन् प्रकल्पे मन्त्रः पदपाठः अन्वयः यथा सायण दिशा वर्तते, सायण महोदयस्य भाष्यं वर्तते तथा अत्र भविष्यति। इत्यनेन प्रकारेण प्रस्तावना पूर्णं कृत्वा वयं अग्रे चलामः। द्वितीयः प्रकल्पः अस्ति आग्नेयपर्वणः परिचयः। आग्नेयपर्वणः द्वितीयः प्रकल्पः अस्ति आग्नेयपर्वणः वर्णविषयाः। यतोहि पूर्वे प्रतिपादितम् अस्ति पूर्वार्चिक उत्तरार्चिकयोः मध्ये विभक्तमस्ति सामवेदः। तर्हि पूर्वार्चिके चत्वारि पर्वाणि सन्ति, यानि नामानि सन्ति आग्नेयं पर्व, ऐन्द्रं पर्व, पवमानं पर्व, आरण्यकं पर्व च। अत्र आग्नेयं पर्व, ऐन्द्रं पर्व, पवमानं पर्व, आरण्यकं पर्व च। अत्र आग्नेयं पर्व प्रथमं पर्व अस्ति। अस्मिन् द्वादश खण्डाः विद्यन्ते। अत्र सर्वत्र दशत्याः सन्ति, परञ्च सर्वासु दशतीषु समानभागेण मन्त्राः न प्राप्यन्ते। यथा दशति इति नाम अस्ति, तर्हि दशमन्त्राणां समूहः इति तु शब्दार्थः कर्तुं शक्यते, परञ्च तत्र भेदः अस्ति। कस्मिन्नपि कुत्रापि अष्टौ मन्त्राः सन्ति, कुत्रापि दशमन्त्राः सन्ति, चतुर्दशमन्त्राः अपि यत्र कुत्रापि सन्ति। अनेन प्रकारेण भेदाः विद्यन्ते। तर्हि आग्नेयपर्वणि अग्निदेवतानां प्रीतये मन्त्राः प्रतिपादिताः सन्ति। प्रथमः मन्त्रः अग्नयाया हि वीतये गृणानो हव्यदातये निहोता सत्सिवर्हिषि इति पूर्वे प्रकल्पे मया व्याख्यातम्। इदानीम् अहम् अस्ति कि यथा वयं यत्किमपि देवानां कृते स्वाहा कुर्मः, देवानां कृते समर्पणं कुर्मः, तेन देवाः प्रसन्नाः भवन्ति। तर्हि प्रसन्नो भूत्वा ते यत्किमपि दास्यन्ति अथवा आशीर्वादं ते प्रदानं कुर्वन्ति, तर्हि तेन आशीर्वादेन मनुष्याः मानवाः कृतकृत्याः भवन्ति। अनेन प्रकारेण देवीभिर्मानुषे जने अस्मिन् पर्वणि चतुर्दशोत्तर अग्रे चलामः। सामवेदस्य ऐन्द्रपर्वणः वर्णविषयाः अस्मिन् प्रकल्पे भविष्यन्ति। तर्हि ऐन्द्रपर्वणि
इंद्र देवता को मंत्राः सन्ति अस्मिन् इंद्रस्य प्रीतये केन प्रकारेण के मंत्राः उच्चार्यन्ते जेन इंद्रः प्रसन्नः भवेत् इति तत्र विचारः अस्ति। अस्य वर्णनं सामवेद संहितायाः द्वितीये अध्याये तृतीये अध्याये चतुर्थे अध्याये च प्राप्यते। अतः एतेषु अध्यायेषु कथम इंद्रस्य प्रसन्नार्थं मंत्राः तत्र संग्रहीताः सन्ति एतत् सर्वं व्याख्यातम् अस्ति। अग्रिमे प्रकल्पे पौमान कांडस्य द्वितीय दशत्याः परिचयः विद्यते। पौमान कांडस्य द्वितीयां दशत्यां दशमंत्राः सन्ति। एतेषां सर्वेषां मंत्राणां आधारः सोमः अस्ति। यतो हि इंद्रस्य अत्यंत प्रीतिकरः पदार्थः अस्ति स सोमः एव अस्ति। अत्र पौमानस्य नाम सोमस्य यो वर्णनं क्रियते। पूर्वम् अपि मया प्रतिपादितम् सोमलता द्वारा एव सोमयज्ञस्य संपादनं भवति। तर्हि सोमलतायाः अत्र स्तवनम् अस्ति, पौमानस्य स्तवनम् अस्ति, तथा च सोमे के गुणाः वर्तन्ते तेषां सर्वेषां गुणानां वर्णनम् अस्यां दशत्याम्। अतः अग्रिमे प्रकल्पे प्रसोमासो इत्यारभ्य मंत्रद्वयस्य भाष्यं भविष्यति। अत्र संहितायां मंत्रः प्राप्यते प्रसोमासो मदच्युतः श्रवसेनो मघोनां सुता विदथे अक्रमः। अस्य मंत्रस्य पदपाठः अस्ति प्र सोमासः मद च्युतः श्रवसे नः मघोनां सुताः विदथे अक्रमुः। अत्र प्र प्रकर्षेण सोमासः सोमाः मदच्युतः मदश्राविणः श्रवसे अन्नाय नः अस्माकं मघूनां हविष्मतां सुताः अभिसुताः विदथे यज्ञे अक्रमुः गच्छन्ति प्राक्रमुः प्रगच्छन्ति। सामवेद संहितायाः अस्य मंत्रस्य भाष्ये सायणाचार्याः लिखन्ति सोमासः सोमाः मदच्युतः मदश्राविणः सुता अभिसुताः संतः मघोनं हविष्मतां नः अस्माकं संबंधिनी विदथे यज्ञे श्रवसे अन्नाय कृते वा प्राक्रमुः प्रगच्छन्ति मघोनां मघोनः इत्यपि पाठः विद्यते। अत्र सोमस्य गुणस्य वर्णनम् अस्ति। सोमे के गुणाः प्रतिपादिताः सन्ति सर्वेषां वर्णनं क्रमशः अस्ति, परञ्च केवलम् अस्यां दशत्याम् एव सर्वेषां गुणानां वर्णनं भविष्यति इति नास्ति। केचन गुणाः सन्ति येषां वर्णनम् अत्र भवितुं शक्यते, यतो हि अत्र केवलं दशमन्त्राः एव स्वीक्रियन्ते। तर्हि द्वितीये मन्त्रे प्राप्यते प्रसोमासो विपश्चितोपो नयन्त ऊर्मयः वनानि महिषा इव। अस्य मन्त्रस्य पदपाठः प्राप्यते प्रसोमासः विपश्चितः विपः चितः अपः नयन्त ऊर्मयः वनानि महिष इव। अस्य मन्त्रस्य आचार्याः शयनमहोदयाः प्रणाम प्रकरसः
प्रकर्षेण क्रियते इति प्र प्र उपसर्गः अस्ति प्र प्राप्सम इत्यादि भवन्तः जानन्ति सोमरसः सोमाः विपश्चितः मेधाविनः नयन्तः पात्राणि प्रतिगच्छन्ति अपः जलम् ऊर्मयः तरंगादयः वनानि वनेषु महिषा प्रवृद्धा मृगा इव इवनाम सदृशः अस्य मन्त्रस्य भाष्ये ते लिखन्ति विपश्चितः मेधाविनः सोमासः सोमाः प्रणयन्त पात्राणि प्रतिगच्छन्ति किमिव उप ऊर्मयः अपः इति षष्ठी व्यत्ययेन द्वितीया अपामूर्मयः अत एव बहवृचा अपान्नयन्ति इति पठन्ति ते यथा सततम् उद्भवन्ति तदवत् बाहुल्येयं दृष्टान्तः अर्थतो दृष्टान्तान्तरम् अभिधीयते वनानि महिषाः प्रवृद्धा मृगा इव अनेन प्रकारेण अस्य मन्त्रस्य भाष्यं सामवेद संहितायां प्राप्यते अग्रिमः मन्त्रः अर्थात् पौमानकाण्डस्य द्वितीयादशत्याः तृतीयः मन्त्रः इत्थं प्राप्यते पवस्वेन्दो वृषासुतः कृधि नो यशसे जने विश्वा अपदिशो जहि षष्ठः प्रकल्पः अस्ति पवस्वेन्दो इत्यारभ्य मन्त्रद्वयस्य भाष्यम् इत्यस्यैव भाष्यम् अत्र उच्यते अत्र मन्त्रः अस्ति पवस्वेन्दो वृषासुदः कृधिनो अयसे जने विश्वा अपदिशो जहि तर्हि अत्र पदपाठः विद्यते पवस्व इन्दो वृषा सुतः कृधो नः यशसः जने विश्वा अप द्विषः जहि अस्य मन्त्रस्य पवस्व अर्थात् क्षर क्षर शब्द अस्ति पवस्व नाम क्षर इन्दो सोमः वृषा मनोरथानां पूरयन् सतु अभिषुतः कृधिं कुरु नौ अस्माकं यशसः यशस्विनः जनः जनः विश्वाः सर्वे अपः जलं द्विषः शत्रून् जहि मारय इति अत्र भाष्यं कुर्वन्ति आचार्याः हे इन्दो सोम सुतः अभिसुतः वृषा सेक्ता त्वं पवस्य धारया क्षर जने जनपदेषु नः अस्मान् यशसः यशस्विनः कृधिं कुरु विश्वा सर्वान् द्विषः द्वेष्टृन् शत्रून् जहि मारय अयं मन्त्रः सामवेदसंहितायाः क्रमे एकोनशीत्युत्तर चतुःशततमो मन्त्रः अस्ति अनेन प्रकारेण अयं मन्त्रः सञ्जातः अग्रिमः मन्त्रः अस्ति वृषा ह्यसि भानुना द्युमन्तं त्वां हवामहे पवमानः स्वर्दृशम् अस्य मन्त्रस्य पदपाठः वृषा हि असि भानुना द्युमन्त तवा हवामहे पवमान स्वर्दिशं स्वः दृशम् वृषा अभिलषितानां वर्षिता असि भवसि हि खलु भानुना तेजसः द्विमन्तं दीप्तिमन्तं तव त्वां हवामहे आह्वयामहे पवमान पूयमान स्वर्दिशं सर्वस्य दृष्टारम् अस्य मन्त्रस्य भाष्यं कुर्वन्ति आचार्याः हे सोम त्वं वृषा अविलसित फलानां वर्षिता असि हि भवसि खलु तस्मात् ते पवमान पूयमान पुनान वा सोम स्वर्दृशं सर्वस्य द्रष्टारं भानुना तेजसा द्युमन्तं दीप्तिमन्तं अतिशयेन तेजस्विनम् इत्यर्थः स्तुतिमन्तं वा तवा त्वां हवामहे यज्ञेषु आह्वयामहे इत्यनेन प्रकारेण अस्य मन्त्रस्य भाष्यं
प्रतिपादितम् अस्ति। अग्रिमः प्रकल्पः अस्ति इन्दुः पविष्ठ इत्यारभ्य मन्त्रद्वयस्य भाष्यम्। तर्हि अस्मिन् मन्त्रः अस्ति इन्दुः पविष्ठचेतनः प्रियः कवीनां मतिः सृजदस्वं रथीरिव। अस्य मन्त्रस्य पदपाठः इन्दुः पविष्ठः चेतनः प्रियः कवीनां मतिः सृजत अश्वं रथि इव। इन्दुः सोमः चेतनः प्रज्ञापकः प्रियः देवानां प्रीतिकरः पविष्ठः पवते कवीनां क्रांतकर्मणां मतिः स्तुतिः सृजत धारयति अश्वं हयं रथीरिव रथीव उर्मिम्। अस्य भाष्यं कुर्वन्ति आचार्याः शायण महोदयाः। चेतनः प्रज्ञापकः प्रियः देवानां इन्दुः सोमः कवीनां क्रांतकर्मणां स्त्रोत्रीणां मतिः मत्या स्तुत्या पविष्ठ पवते अश्वं हयं रथीरिव रथीव उर्मिम्। अनेन प्रकारेण अस्य भाष्यम् अस्ति। अग्रिमः मन्त्रः अस्ति अश्रिक्षत प्रवाजिनो गव्यासो मासो अश्वया शुक्रासो वीरयाशवः। तर्हि अत्र अस्य मन्त्रस्य पदपाठः विद्यते अश्रिक्षत प्रवाजिनः गव्या सोमासः अश्वया शुक्रासः वीरया आसवः। अश्रिक्षत अर्थात असृजत, प्र अर्थात प्रकर्षेण, वाजिनः बलवन्तः, गव्या गवेक्षया, सोमासः सोमः, अश्वया अश्वेक्षया, शुक्रासः वीर्ययुक्तः, वीरया वीरेक्षया, आसव शीघ्रम्। तत्र वाजिनः बलवन्तः, आसवः वेगवन्तश्च, सोमासः सोमाः, गव्या गवेक्षया, अश्वया अश्वेक्षया, वीरया वीरेक्षया च प्रासृक्षत ऋत्विग्भिः प्रकर्षेण सृज्यन्ते। अनेन प्रकारेण आचार्य शायण महोदयाः साम संहितायां भाष्यं कुर्वन्ति। सर्वेषां संरचना कथम अभवत्, सर्वेषां निर्माणं कथं जातं, केन मन्त्रेण कस्य उत्पत्तिः अभवत्, एतत् सर्वं संहितायां प्रतिपादितम् अस्ति। तत्र विविधाः मन्त्राः सन्ति, सर्वेषु मन्त्रेषु वैशिष्ट्यं विद्यते। अग्रिमः प्रकल्पः अस्ति पवस्वदेव इत्यारभ्य मन्त्रद्वयस्य भाष्यम्। पवस्वदेव आयुषगिन्द्र गच्छतु ते मदः वायुमारोह धर्मणा। अत्र पदपाठः अस्ति पवस्व देवः आयुषक इन्द्रं गच्छतु ते मदः वायुम् आरोह धर्मणा। पवमानः सोमः अजीजनत अजनयत दिवः द्विलोकस्य चित्रं विचित्रं नः अस्माकं तन्यतुं विस्तर्तुं वज्रवत् ज्योतिः तेजः वैश्वानरः वैश्वानराख्यः बृहत् अर्थात् महत्। अस्य मन्त्रस्य भाष्यं विद्यते पवमानः सोमः बृहत् महत् वैश्वानरं वैश्वानराख्यं ज्योतिः तेजः दिवः द्विलोकस्य चित्रं विचित्रं तन्यतुं न असनिमिव अजीजनत अजनयत इति भाष्यं प्राप्यते सामवेद संहितायाम्। अग्रिमः प्रकल्पः अस्ति परिस्वानासा इत्यारभ्य मन्त्रद्वयस्य भाष्यम्। परिस्वानासः इन्दवो मदाय बर्हणा गिरा मधो अर्षन्ति धारया। अस्य मन्त्रस्य पदपाठः विद्यते परिस्वानासः इन्दवः मदाय बर्हणा गिरा
मधो अर्षन्ति धारया परि उपरि स्वानासः सुवानाः इन्दवः दीप्ताः मदाय आनन्दाय बर्हणा महत्या गिरा वाणी स्तुतिरूपा मधो मदकराः अरसन्ति अधाक्षरन्ति धारया धारारूपेण। अत्र भाष्यं कुर्वन्ति अस्य मन्त्रस्य आचार्याः, स्वानासः सुवानाः अभिशूयमाणाः इन्दवः दीप्ताः बर्हणा महत्या गिरा स्तुतिरूपया वाचा मधो इति विभक्ति व्यत्ययः। मधोः पदकराः सोमाः धारया सह देवानां मदाय तदर्थं पर्यसन्ति दशा पवित्रा दधाक्षरन्ति इत्यर्थः। अनेन प्रकारेण अत्र अस्य मन्त्रस्य भाष्यं प्राप्यते। अग्रिमः मन्त्रः अस्ति, परिप्राशिष्य दत्कविः सिन्धोरुर्मावधिश्रितः कारुं बिभ्रत्पुरुष्प्रियम्। अस्य मन्त्रस्य पदपाठः अस्ति, परिप्राशिष्यदत् कविः सिन्धोः उर्मो अधिश्रितः कारुं बिभ्रत्पुरुष्प्रियम्। परि उपरि, प्राशिष्यत् परिष्यन्दते, कविः मेधावी, सिन्धोरुर्मावधिश्रितः आश्रितः, कारुं स्तोतारं बिभ्रद्धारयन्, पुरुस्पृहं बहुभिस्पृहणीयम्। अतो हि अस्य मन्त्रस्य भाष्यं कुर्वन्ति आचार्याः, परिः प्राशिष्यत् परिष्यन्दते, कविः मेधाविः, सिन्धोरुर्मावधिश्रितः आश्रितः, सन् पुरुस्पृहं बहुभिस्पृहणीयम्, कारुं स्तोतारं बिभ्रत् धारयन् सोमः परिष्यन्दते इति सम्बन्धः। कारुं कारम् इति अर्थः अस्ति। अनेन प्रकारेण एतेषां दशमन्त्राणां भाष्यं कुर्वन्ति आचार्याः शायणमहोदयाः। पवमान् काण्डस्य प्रथमखण्डस्य द्वितीयां दशत्याम् एते दशमन्त्राः प्राप्यन्ते। एतेषां दशमन्त्राणां पदपाठः भाष्यादिकं सर्वं सायणमहोदयानुसारेण तथा च पदपाठकारः गार्ग्यमहोदयानुसारेण अत्र सर्वं प्रतिपादितम्। पुनः किञ्चित् विचारं कुर्मः अग्रिमः प्रकल्पे। तर्हि अस्माकम् अग्रिमो प्रकल्पः अस्ति सामवेदीयस्वराणां परिचयः। सामवेदे उदात्तस्य कृते एकम् अङ्कं दीयते। अत्र अङ्के स्वराणां प्रदर्शनं भवति। स्वरितस्य कृते द्विसङ्ख्याकम् अङ्कं दीयते। अनुदातस्य कृते त्रिसङ्ख्याकम् अङ्कं दीयते। अत्र एकः मन्त्रः अस्ति, आते वत्सा मनो यमत्परमाचित् सदस्थात् अग्ने तमां कामये गिरा। अत्र उच्चार्यते स्वरानुसारेण अन्तिमोदात्त अस्ति गिरा मध्ये रा। तर्हि अत्र उदात्तस्य कृते एकम् अङ्कं दीयते उदात्तस्योपरि। तेन नियमेन गिरा इत्यस्मिन् रा उपरि एकम् अङ्कं भविष्यति। परञ्च सामवेदसंहितायाम् अस्मिन् मन्त्रे अन्तिमोदात्तस्वरकारणात् रा उपरि अङ्कद्वयस्य निर्देशः प्राप्यते। अर्थात् अत्र द्वे अपि निर्देशः भवति। विशिष्टो अयं संकेतः, यदा एककालावच्छेदेन उदात्तद्वयस्य प्रयोगो क्रियते तथा प्रथमोदात्तोपरि एकाङ्कः तथा द्वितीयोदात्तस्तु चिह्नरहितो भवति, एवमेव तदनन्तरं स्वरितोपरि अङ्कद्वयस्य वर्णनं कृत्वा र इत्यस्य प्रयोजनं क्रियते। अनेन प्रकारेण द्वे उ, अनेन प्रकारेण
तत्र सामवेदे स्वराः निर्दिष्टाः सन्ति। एकः द्वे त्रीणि इत्यादिकं सर्वं भवति। यथा एकः मन्त्रः सामवेदस्य अहं गानपूर्वकम् अत्र श्रावयामि। नामस्तौ होग्नाय ओजसाय गृणानो हव्यदातये निहोता सत्सेबर्हिषि। अनेन प्रकारेण मन्त्राणां प्रयोगः क्रियते, स्वराणां प्रदर्शनं क्रियते। अत्र सर्वत्र स्वराणां प्रदर्शनं भवति, अत्र सर्वत्र अङ्गुल्योपरि सङ्केताङ्कस्य निर्देशः भवति। यथा यत्र रकारः अस्ति तस्य कृते वामहस्तस्य प्रयोगः भवति, अन्यस्य कृते दक्षिणहस्तस्य प्रयोगः भवति। साम संहितायां ये मन्त्राः प्राप्यन्ते ते तु संहितावत् पठ्यन्ते, परञ्च गानपद्धतौ ये मन्त्राः प्राप्यन्ते तेषां सर्वेषां गानपूर्वकं वाचनं क्रियते। अतः सामवेदस्य स्वराणां विचारपूर्वकं सामवेदीयमन्त्राणां प्रयोगः वस्तुतः तस्य मन्त्रस्य यत्किमपि निर्धारितम् उद्देश्यम् अस्ति तत्सर्वं प्रददाति। एतावता सामवेदीजनानां कृते एषः निर्देशः अस्ति, तस्य कृते अयं शरीरः वीणा अस्ति, वीणावत् शरीरस्य वादनं क्रियते, तथा च अङ्गुल्योपरि यथा स्वराणां निर्देशः क्रियते तर्हि तानानि सन्ति सप्तस्वरा त्रयोग्रामाः मूर्छनास्त्वेकविंशति ताना एकोनपञ्चाशत् इत्येतत् स्वरमण्डलम् इति लिखितम् अस्ति। अतः एतेषां सर्वेषां विचारपूर्वकं नारदीयशिक्षायाम् इतोपि अधिकं वर्णनम् अस्ति। सर्वेषाम् अत्र वर्णनं न भवितुं शक्नोति, यतोहि नियतकालः विद्यते। नारदीयशिक्षायां सामगान विषये विविधाः नियमाः प्रतिपादिताः सन्ति। सामवेदीयमन्त्राणां गानार्थं, संहितायाः मन्त्राणां पठनार्थं, स्वराणां प्रदर्शनार्थम् अवलोकनार्थं च। अतः सामवेदस्य विषये इदानीम् अयं प्रकल्पः प्रपूरितो भवति। मन्ये भवतां सर्वेषां कृते अयं प्रकल्पः अतीव उपादेयः भविष्यति इति मनसि अस्माकं कामना विद्यते इति विचिन्त्य अस्माकं मनसि एवम् आयाति सामवेदस्योपरि विशिष्टाध्ययनस्य आवश्यकता विद्यते, तर्हि भवन्तः सर्वे प्रयासं कुर्वन्तु। अतः सामवेदाय नमो नमः इति उक्त्वा अहम् अत्र विरमामि। नमो नमः, धन्यवादः।